अंतरिक्षम तत्द्रवइम पुण्य सुश्लोकम यजमानाय कृण्वति अष्टौ देववदवत्सोम्यासः चरत्रो रेवीरजरात्रविद्धाः ते यज्ञम् वान् दुरजतः परस्तार संवत्सरेणमृतज्ञस्वस्ति यज्ञम् नः वान् दुवदवः पुरस्तार दक्षिणतोऽभिजम् दुःश्रविद्धाः पुण्यम् नक्षत्रमभिसंविशाम मानो अरादिरघशकुंसाघन् क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुंसदभिजग्वसिद्धः तौ रेवेभ्यः कृणुतो दीर्घमाजुः शतकौसहस्राभिजजा निधत्तः यज्ञम् नो राजा वरुण उपजातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रकौशदभिजग्जुषाणम् दीर्घमाजुप्रतिरद्भेदजानि अज एकपादुदगात् पुरस्तात् भूतानि प्रतिमोदमानः तस्य रेव प्रथमयन्ति सर्वे प्रोष्ठपदासो अमृतस्य गोपाः बिभ्रातपारः समिधान उग्रः आन्तरिक्षमरुहद गञ्जाम् सगुं सूर्यम् देवमजमेकबालम् प्रोष्ठपदासो अनुयन्ति सर्वे अहिद्बुद्धिज प्रथमानजेति श्रेष्ठो देवानामुदमानुषाणाम् सम्ब्राह्मणाः सोमपाः सोम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वारजेकमभिगम्म देवाः प्रोष्ठपदास इति जानुवरन्ति ते बुद्धिजम् परिषज्जुग्गुस्तुवन्तः अहिगौ रक्षन्ति नमसोपसत्य पूषारेवत्यन्वीरिबन्धा पुष्टिपदेवशुभाजभस्यौ इमानि हव्या प्रयदाजुषाणा सुगैर्नो जानैरुपजादान् यज्ञम् क्षुद्रान् पशून् रक्षतु रेवदीनः गावो नो अश्वागो अन्वेदुभूषा अन्नगो रक्षन्तो बहुधा विरूपम् वाजगौ धनुताञ्जमानाय यज्ञम् तरश्विना वद्वजोपजाताम् शुभङ्गमिद्धौ सुजमेभिरश्वैः सन्नक्षत्रगो हविषाजन्तौ मध्वा संवृत्तौ जजुषादमक्तौ यौ देवानाम् भिदजौ हव्यबाहौ विश्वस्य धूपामृतस्य गोपौ तौ नक्षत्रम् जुजुषाणोपजाताम् नमो द्विभ्याम् कृणुमो द्विजिभ्याम् अपपाप्मानम् भरणे भरन्तु तज्ञमो राजा भगवानुविजग्दाम् लोकस्य राजा महतो महानुहि सुगन्नः पन्थामभयम् कृणोतु यस्मिन्नक्षत्रे यमयेति यस्मिन्नेनमभ्यजिञ्चन्तरेवाः तरस्य चित्रको हविषाजाम अपपाप्मानम् भरणीद्भरन्तु निवेशनीयत्ते देवा अदधुः प्रियमेव वरुन्धे श्रीदेवादे पुनर्निवेद्याः क्षेमो वैराष्ट्रस्य धीतो वादः क्षेममेव वरुन्धे वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयदरदिजे बोधकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयि तु विजयताम् सर्वसाम्राज्यलक्ष्मीः ईशानाम् जगतो यवेङ्गणपतेर्विष्णो परम् प्रेयसीम् तद्वक्षद्धननित्यवाधरधिकाम् रक्षान्ति संवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम्
पद्मादास्थाम् द्रिजम् वात्सल्यादिगुणोद्बलाम् भगवतीम् वन्दे जगन्मातरम् श्रियःकान्दाय कल्याणनिधये निधयेत्तिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् బండి విరిచి పిన్న పాపలతో నాడి బండి విరిచి పిన్న పాపలతో నాడి దుండగిడు వచ్చి దోబుచి దుండగిడు వచ్చి దోబుచి బండి విరిచి పిన్న పాపలతో నాడి దుండగిడు వచ్చి దోబుచి దుండగిడు వచ్చి దోబుచి
కంటి కంటి నీలువు చక్కంది మేను దండలును పండు చూపులను చూచి నవ్వుము